श्री गुरुभ्यो नमः। हरि ओम। श्री महागणाधिपतये नमः। श्री महागणाधिपतये नमः। श्री महागणाधिपतये नमः। अद्य ब्रह्मणः द्वितीय परार्धे श्वेतवराह कल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथम पादे जम्बूद्वीपे भरतवर्षे भरतखंडे मेरोः दक्षिण दिग्भागे श्रीशैलस्य ईशान्य प्रदेशे कृष्णाकावेर्योर्मध्यदेशे तेनालीपट्टणे श्री विरोधिनाम संवत्सरं पुष्यमासं अमावास्य సరైన 2010 సంవత్సరం జనవరి 15వ తారీఖు నాటి సూర్యగ్రహణం. ఈ సహస్రాబ్దిలోనే సుదీర్ఘ సూర్యగ్రహణంగా అద్భుతమైనటువంటి ఆకాశ విన్యాసం, అద్భుతమైనటువంటి సూర్య విన్యాసం, ఆ సమయంలో చేస్తున్నటువంటి సూర్యాష్టక ప్రార్థన, సూర్యాష్టకం. ఓం आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते सप्तास्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृंहितं तेजसां पुञ्जं वायुराकाशमेव च प्रभुस्त्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहं बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं लोककर्तारं महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं श्रीविष्णुं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठे नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् अमिषं मधुपानं च यः करोति रवेर्दिने सप्तजन्म भवेत् रोगी जन्म जन्म दरिद्रता स्त्रीतैलमधुमांसानि ये त्यजन्ति रवेर्दिने नव्याधिशोकदारिद्र्यं सूर्यलोकं च गच्छति इति श्री सूर्याष्टकं सम्पूर्णम्। ओम शांति शांति शांति। ओम शांति शांति शांति।